श्रीगुरुभ्यो नमः। हरिः ओम्। अथ श्रीशिवमहिम्नः स्तोत्रम्। श्रीपुष्पदन्त उवाच। महिम्नः पारं ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि त्वदसन्ना त्वयि गिरः। अथावाच सर्वस्वमतिपरिणामावधिगृणन् ममापेशस्तोत्रे हरनिरपवादः परिकरः। अतीतपन्थानं तव च महिमा वाङ्मनसयोरतद्व्यावृत्यायं चकितमभिदत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः। मधुस्वीता वाचः परममृतं निर्मितवतस्तव ब्रह्मन् किं वागपि सुरगुरोर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पूनामित्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता। तवैश्वर्यं यत्तज्जगदुदयरक्षा प्रलयकृत त्रयीवस्तु व्यस्तं त्रिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वृद्रमणीयां रमणीं विहन्तुं व्याक्रोशिं विदधतयैके जडधीयः। किमीयः किङ्कायः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादान इति च। अतर्कैश्वर्ये त्वयि नवसरदुरस्थो हतधीयः कुतर्कोऽयं कांश्चिन् मुखरयति मोहाय जगतः। अजन्मानो लोकाः किमवयववन्तोऽपि जगताम् अधिष्ठातारं किं भविर्नादृत्य भवति। अनीशो वा कुर्याद् भुवनजन्येकपरिकरो यतो मन्दास्त्वां प्रत्यमरवर संशयरतैमे। त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदपथ्यमिति च। रुचीनां वैचित्र्यादृजुकुटिलनानापथजोषां नृणामेको गम्यस्त्वमसि पयसामर्णवैव। महोक्षः खट्वाङ्गं परशुरजिनां भस्मफणिनः कपालं चेत्ति यत्तव वरदतन्त्रोपकरणम्। सूरास्तां तां वृद्धिं ददति तु भवद्भ्रूप्रणीतां न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति। ध्रुवं कश्चित् सर्वं सकलं परस्त्वध्रुवमिदं परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये। समस्तेऽपेतस्मिन् पुरमथनतैर्विस्मित इव स्तुवं जिह्वेमि त्वां न खलु ननु दृष्टा मुखरता। तवैश्वर्यं यत्नाद्यदुपरि विरिञ्चो हरिरथः परिच्छेतुं याता वनलमलस्कन्दवपुषः। ततो भक्तिश्रद्धा भरगुरुवृणाभ्यां गिरीशयत स्वयं तस्तेताभ्यां तव किमनुवृत्तिर्न फलति। अयत्नादापाद्य त्रिभुवनवैर्व्यतिकरं दशास्यो यद्बाहुन भृतृणकण्डुपरवशान् शिरः पद्मश्रेणिरजतचरणाम्भोरोबलेः स्थिरायास्त्वद्भक्तिर्स्त्रिपुरहरविस्फूर्जितमिदम्। अमुष्यत्वसेवासमधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदति वसतौ विक्रमयतः। अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुचितो मुह्यति खलः। यदृद्धिं सूत्राण्नो वरद परमोच्चैरपि सतिम् अधश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः। न तश्चित्रं तस्मिन् वरिवसितरी त्वच्चरणयोर्न कस्यात् पिन्यत्यै भवति शिरस्त्ववनतिः। अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्या सिद्ध्यस्त्रिनयन विषं संवृतवतः। सकलमाशः कण्ठे तव न कृतेन श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः। असिद्धार्था नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जैनो यस्य विशिखाः। स पश्यन्नीश त्वामितसुरसाधारणमभू स्मरः स्मर्तव्यात्मा न हि वशिषुपथ्यः परिभवः। महिपादाघाता त्वजति सहसा संशयपदं पदं विष्णोर्भ्राम्यद्भुज परिगुरुग्नग्रहणम्। मुहूर्ध्योर्धौस्तं यात्य निभृतजटा ताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभुता। वियद्व्यापितारा गणगुणितफेनोद्भमरुचिः प्रवाहो पाराम्यः प्रशतलघुद्रष्टुः शिरसि ते। जगद्वीपाकारं जलधिवलयं तेन कृतामित्यनेनैवो नेयं घृतमहिम दिव्यं तव वपुः। रथः क्षोणीयन्ता शतधृतिर्गेन्द्रो धनुरथो रथाङ्गे चन्द्रार्कौ रथचरणपाणीश्वर इति। दिधक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधिः विधेयै क्रीडन्त्यो न
खलु परतन्त्राः प्रबुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयोर्देकोने तस्मिन् निजमुदहरनेत्रकमलं गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षाय त्रिपुरहरजागर्ति जगताम् क्रतौ सुप्ते जागृत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वंस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदानप्रतिभुवं श्रुतौ श्रद्धां बद्ध्वा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः क्रतुपतिर्धीशस्तनुभृतां ऋषीणामात्विर्जं शरणदसदस्याः सुरगणाः क्रतुभेशस्त्वतः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तु श्रद्धा विदुरमभिचाराय हि मखः प्रजानाथं नाथ प्रसवमभिकं स्वां दुहितरं गतं रोहितभूतां रिरमयुषु मृष्यस्य वपुषा धनुष्पाणैर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेद्यापि त्यजति नमगव्याधर्भसः स्वलावण्याशंसाधृतधनुष्यमह्नाय तृण्वत पुराप्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनरतदेहार्द्रघटना तवैति त्वां बद्धा वतवरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहरपिशाच्चाः सहचराः चीता भस्मालेपः सृगपिनकरोटि परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरदः परमं मङ्गलमसि मनः प्रत्यक्चित्ते सविधमदायात्तमरुतः प्रहृष्य द्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्यालादं लदैव निमज्जामृतमये ददन्त्यस्तत्वं किमपि यमिं तत्किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हूतवस्त्वमपस्त्वं व्योमत्वमुधरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न विदमस्सत्तत्वं वयमिह तु यत्त्वं न भवसि त्रयीं त्रिस्रो वृत्तिर्स्त्रिभुवनमथो त्रीनपि सुरान् अकाराध्ये वर्णे स्थिभिरभिदत्तीर्णवीकृतिः तुरीयं ते धाम ध्वनिभिर्वरुन्दाननुभिः समस्तं व्यस्तं त्वां शरणदगृह्णात्योमिति पदं भवः शर्वो रुद्रः पशुपतिरथो ग्रहः सहमहास्तथा भीमेशानावित्यदद्धानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रविहितनमस्योऽस्मि भवते नमो नेदिष्टाय प्रियदवदविष्टाय च नमो नमक्षोदिष्टाय स्मरहरमैष्टाय च नमः नमो वर्षिष्ठाय त्रिनयनयविष्टाय च नमो नमः सर्वस्मै ते तदिदमिति शर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्वोदिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणतिचेतः क्लेशवश्यं क्वचेदं क्व च तव गुणसिमोल्लङ्घिनी शश्वदृद्धिः इति चकितममधिकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी वक्त्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानाम् ईशपारं न याति असुरसुरमुनीन्द्रैरर्चितस्येन्दुमौलिर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलगुरुत्तैः स्तोत्रमेतच्चकार अहरहर्नवध्यं दुर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तपमान्यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरदनायुः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरो परम् दीक्षादानं तपस्तीर्थं ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य कलां नार्हति षोडशीम् कुसुमदशननामा सर्वगन्धर्वराजः शिशुशशिधरमौलिर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकार्षित् दिव्यदिव्यं महिम्नः सुरवरमनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदमोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यं गन्धर्वभाषितम् अनौपम्यं मनोहारी शिवमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता
भक्ता तेन देवेशः प्रीयतां मे सदाशिवः। पुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रणीतो भवति भूतपतिर्महेशः। इति श्रीशिवमहिम्नः स्तोत्रं सम्पूर्णम्।